ॐ श्रीगुरुभ्यो नमः। हरिः ॐ। अथ सर्पसूक्तपारायणम्। ॐ अमीवः वास्तोष्पते विश्वा रूपाण्या विहन् सखा सुषेवा एधिनः यदर्जुनसारमे यदतः पीशङ्गयच्छासे वीवभ्राजन्तरिष्टय उपस्रक्वेषु बप्सातो निषुस्वाप स्तेनं रायसारमे यतस्कारं वा पुनःसर स्तोत्रो निन्द्रस्य रायसि किमस्मान्दुच्छुनायसे निषुस्वाप त्वं सूकरस्यादर्द्रुहितवादर्दर्तु सूकरः स्तोत्रो निन्द्रस्य रायसि किमस्मान्दुच्छुनायसे निषुस्वाप सस्तु माता सस्तु पिता सस्तुष्पा सस्तु विष्पतिः ससन्तु सर्वे ज्ञातयः सस्त्वयमभितो जनाः य आस्ते यश्च चराति यश्च पश्याति नो जनाः तेषां संहन्मो अक्षाणि यथेदं हर्म्यं तथा सहस्राशृङ्गो वृषभो यः सामुद्रादुदाचारत् तेनासहस्येन वयन्निजनान् स्वापयामसि प्रोष्ठेषया वह्येषया नारीर्यास्तल्पशीवारीः स्त्रियो याः पुण्यागन्धास्ताः सर्वाः स्वापयामसि स्वप्नस्वप्नाधिकराणे सर्वन्निष्पापया जनम् आसूर्यमन्यान् स्वापयाव्यूषञ्जाग्र्यामहम् अजागरो नाम सर्पः सर्पिराविषो महान् तस्मिन् हि सर्पः सुधीतस्तेन त्वा स्वापयामसि सर्पः सर्पो अजगारः सर्पिराविषो महान् तस्य सर्पात् सिन्धवस्तस्यागाधमाशीमहि कालिको नाम सर्पो नवनागसहस्राबलः यमुनः ह्रदेहासो जातो यो नारायणवाहनः यदि कालिकादूतस्य यदि काः कालिकाद्भायात् जन्मा भूमिमातिक्रान्तो निर्विषो याति कालिकः आयाहीन्द्रपथिभिरीलितेभिर्यज्ञमिमन्नो भागधेयं जुषस्व तृप्ताञ्जाहुर्मातूलस्येव योषा भागस्ते पैतृष्पसेयी वपामीव यशस्कारं बलावन्तं प्रभुत्वन्तमेव राजाधिपतिर्बभूव सङ्कीर्णनागाश्वपतिर्नराणां सुमङ्गल्यं सततं दीर्घमायुः कर्कोटको नाम सर्पो यो दृष्टिविष उच्यते तस्या सर्पस्या सर्पत्वं तस्मै सर्पनमोऽस्तु ते ये दोरोचने दिवो ये वा सूर्यस्य रश्मिषु येषामप्सु सदस्कृतन्तेभ्यः सर्पेभ्यो नमः या इषावो यातु धानानां ये वा वनस्पतीननु ये वा वटेषु शेराते तेभ्यः सर्पेभ्यो नमः नमो अस्तु सर्पेभ्यो ये के च पृथिवीमनु ये अन्तरिक्षे ये दिवि तेभ्यः सर्पेभ्यो नमः उग्रायुधाः प्रमातिनः प्रवीरा मायाविनो बलिनो मिच्छामानाः ये देवानसूराः पराभावन्तां स्त्वं वज्रेण मघवन्निवारय नवकुलाय विद्महे विषदन्ताय धीमहि
तन्नः सर्पः प्रचोदयात्। ॐ शान्तिः शान्तिः शान्तिः। हरिः ॐ।